recording. नमः सर्वेभ्यः प्रार्थना शुरू करोतु. कृष्ण महोदय भवान् शुरू. वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. राधिका राधिका वदतु. गुरुर्ब्रह्मा वीणा सरस्वती तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा. चित्र सहना भवतु. चित्र सहना भवतु वदतु. चित्र महोदय. ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मां ओम विद्विषावहै. ओम शांति शांति शान्तिः. कृष्णन् महोदय भवान् दट् संस्कृतस्य प्रथमं श्लोकं वदतु. संस्कृतस्य प्रसाराय no the first one. What? पठामि संस्कृतं. ओके. पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्. राधिका भवती संस्कृतस्य तत् वदतु. वीणा भवती संस्कृतस्य प्रसाराय वदतु. संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्. एकनिमिषं तत्र आत्मानम् आहूतम् इति भवितव्यं. टङ्कणदोषः अस्ति तत्र. आत्मानम् आहूतम् इति तत्र दत्तमस्ति. आहूतम् इदानीम् अहं प्रेषितवती न फोटो तस्मिन्. चित्रा भवती गुरुश्लोकं पठतु. गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे. न गुरो परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो. अस्तु वा. व्योमसंस्कृतसंस्थायाः श्लोकः अयम्. अस्मिन् श्लोके किमपि विशेषेण किमपि भवन्तः पश्यन्ति वा? कोऽपि वदतु. अस्मिन् श्लोके विशेषं कोऽपि विशेषः अस्ति. अहं पठामि. गुरुरेव गति गुरुः एव गतिः गुरुमेव भजे गुरुणा एव गुरुणैव सह अस्मि. ऐ एम् जस्ट् ब्रेकिङ्ग् इट्. नमो गुरवे. न गुरोः परमं शिशिरस्मि गुरोः मतिरस्मि गुरौ मम पाहि गुरो. अहं मन्दं मन्दं पठितवती यतः भवन्तः अवगमने सुलभं भवति इति. इदानीं वदतु. अस्मिन् कमपि विशेषं दृश्यते वा? सन्धि न तत्र पश्यतु. गुरुरेव गतिः गुरुमेव भजे गुरुणैव सह अस्मि नमो गुरवे. न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो.
So how many? I think all the vibhaktis are there for Guru. Exactly. अस्मिन् श्लोके सर्वाः विभक्तयः सन्ति तत्र गुरु इति शब्दस्य प्रथम द्वितीय एकवचनं गुरुः गुरुं गुरुणा गुरवे गुरोः गुरौ हे गुरु अस्तु वा तदेव तस्य विशेषः अस्मिन् श्लोके व्योमसंस्कृतसंस्थायाः प्रार्थनाश्लोकः अयम् अस्तु वा सो इदानीं वयं प्रतिकक्षायाम् सर्वान् श्लोकान् वदामः अस्तु वा and इदानीं स्क्रीन् शेर् करोमि पश्यामि कथम् आगच्छति इति तत्र स्लैड् शो इति करोमि अर्धं कृतम् अस्माभिः गतकक्षायां अर्धं कृतमस्ति एतत् सर्वं कृतं न एतत् इदमपि कृतं न स्त्रीलिङ्गे सर्वासु विभक्तिषु ईकारान्त स्त्रीलिङ्गः सर्वं कृतं इदमपि कृतम् इति मन्ये पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे न कृतं अस्तु चित्र भवती पठतु शत्रुप्रत्यये रूपाणि पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे पठन् पठन्तौ पठन्तः पुल्लिङ्ग स्त्रीलिङ्गे पठन्ति पठन्त्यौ पठन्त्यः नपुंसकलिङ्ग पठत् पठति पठन्ति अस्तु वा देन् कृष्णन् महोदय भवान् पठतु पुल्लिङ्गे शृण्वन् शृण्वन्तौ शृण्वन्तः स्त्रीलिङ्गे शृण्वती शृण्वत्यौ शृण्वन्त्यः नपुंसकलिङ्गे शृण्वत् शृण्वती शृण्वन्ति राधिका ददत् ददतौ ददतः ददति ददत्यौ ददत्यः ददत् ददति ददति ददन्ति वीणा कुर्वन् पुल्लिङ्गे कुर्वन् कुर्वन्तौ कुर्वन्तः स्त्रीलिङ्गे कुर्वती कुर्वत्यौ कुर्वत्यः नपुंसकलिङ्गे कुर्वत् कुर्वद् कुर्वत् कुर्वति कुर्वन्ति अस्तु वा इदानीं अभ्यासः भवति तत्र पश्यतु आप्नोति आप्नुवन् आप्नुवति आप्नुवन् इति पुल्लिङ्गे आप्नुवति इति स्त्रीलिङ्गे यतः प्रथम लट्लकारे प्रथमपुरुषे एकवचने आप्नोति इति भवति तत्र आप्नुवन्ति इति न आप्नुवति इति भवति पठति चेत् पठन्ति इति भवति न यतः ह्रस्व आकारः अस्ति ति इति प्रत्ययस्य पूर्वं परन्तु आप्नोति इति तत्र ह्रस्व आकारः न अतः स्त्रीलिङ्गे आप्नुवति इति भवति स्फुटति चित्रा भवती वदतु स्फुटन् स्फुटन्ति स्फुटन्ति यतः ति इत्यस्य पूर्वं ह्रस्व आकारः अस्ति चेत् स्फुटन् स्फुटन्ति कृष्णन् महोदय भवान्
मिलति लट्लकारं मिलति मिलन् मिलन्ति अस्तु वा राधिका स्पृशन्ति वीणा वीणा महोदय निद्राति निद्रन् निद्रन्ति निद्राति निद्रान् ओके निद्राति निद्रान् तत्र द्वावपि रूपे सन्ति स्तः तत्र निद्रान् निद्राति निद्रान्ति निद्रान्ति द्वावपि चित्रा महोदय भवती पठतु भाति सो भाति बात् बान् बहुवचन रूपं दृष्ट्वा ति इति निष्कासयामः चेत् शत्रुप्रत्ययरूपं भवति भाति बातः भान्ति इति भवति भान्ति इति तत्र ति इति निष्कासयामः चेत् किम् अवशेषं भान् इति और प्रथमपुरुषे एकवचने भाति इति भवति ति इत्यस्य पूर्वं ह्रस्वाकारः न परन्तु अत्रापि विशेषरूपं भाति भान्ति द्वे अपि स्तः तत्र विशेषरूपं यत्र यत्र भवति तत्सर्वं दत्तमस्ति यतः दि स्लैड् सम्यक् पठन्तु कण्ठस्थी अपि कुर्वन्तु यतः विशेषरूपाणि के इति कानि इति अत्र स्लैड् तः अवगम्यं भवति क्षिपतः इदानीं कृष्ण महोदय क्षिपतः द्विवचनं खलु द्विवचनं अतः you have to give the द्विवचनं क्षिपतः क्षिपन्तौ क्षिपन्त्यौ क्षिपतः इति तस्य एकवचनं क्षिपन् इति भवति द्विवचनं क्षिपन्तौ स्त्रीलिङ्गे क्षिपन्ति इति भवति द्विवचनं क्षिपन्त्यौ इति भवति यतः अग्रिम अभ्यासः मिश्र अभ्यासः स्त्रीलिङ्गे पुल्लिङ्गे सर्वासु विभक्तिषु भवति अतः अत्र एवं दत्तमस्ति अग्रिम अभ्यासः सुलभाय भवति इति पचन्ति राधिका अत्र पचन्ति इति वचनं किम् एकवचनं वा बहुवचनम् अतः एकं पचन्तः पचन्त्यः पचन् पचन्तौ पचन्त्यः अस्तु वा पचति इति लट्लकारे प्रथमपुरुष एकवचनस्य रूपं भवति पचति इति अतः ति तस्य पूर्वं ह्रस्वाकारः अतः शत्रुरूप पचन् इति शत्रुप्रत्ययान्त प्रथमाविभक्ति एकवचनरूपं भवति बहुवचने पचन् पचन्तौ पचन्तः स्त्रीलिङ्गे पचन्ति इति भवति पचन्ति पचन्त्यौ पचन्त्यः नदी शब्दवत् नदी नद्यौ नद्यः अस्तु वा मार्जयतः इदानीं वीणा महोदय मार्जयतः दट् इस् द्विवचने मार्जयन्तौ and मार्जयन्त्यौ इदानीं चित्रमहोदय भवती वदतु कृद्यति कृद्यन् कृद्यन्ति कृद्यन्ति अस्तु कृष्ण महोदय भवान् गणयन्ति बहुवचनं गणयन्तः पुल्लिङ्गे
गणयन्त्यः स्त्रीलिङ्गे। अस्तु वा? अस्तु। अत्र पश्यतु, अत्र चिनोति इति एतदपि भिन्नरूपं भवति। चिन्वत्, चिन्वति, चिन्वन्ति, चिन्वत्, चिन्वति, चिन्वन्ति। विकसति। इदानीं राधिका विकसति। विकसति, विकसन्ति। एतत् शत्रुप्रत्ययान्त रूपाणि नपुंसकलिङ्गे। अस्तु वा? स्त्रीलिङ्गरूपाणि दृष्टवन्तः वयं। स्त्रीलिङ्गरूपाणि नदी शब्दवत् भवन्ति। अस्तु वा? स्त्रीलिङ्गनिर्माणं कथं भविष्यति इति अवगतं किल? कुत्र न अस्ति, कुत्र न अस्ति इति। अस्तु वा? अवगतं न? तदनन्तरं नदी शब्दवत् भवति। नदी, नद्यौ, नद्यः, तादृशरूपेण नदी शब्दवत् भवति। इदानीं वयं शत्रुप्रत्ययान्तरूपाणि नपुंसकलिङ्गे पश्यामः। आचरति। इदानीं वीणा महोदय भवती वदतु। आचरति, आचरत्, आचरति, आचरन्ति। चित्रा महोदय। जनयति, जनयत्, जनयन्ति, जनयति। जनयत्, जनयति, जनयति, जनयन्। अत्र पतति। कृष्णन् महोदय। पतति, पतत्, पतति, पतन्ति। राधिका महोदय गच्छति, वदतु। गच्छति, गच्छन्ति। वीणा महोदय। नश्यति will be नश्यत्, नश्यति, नश्यन्ति। चित्रा। प्रचलति, प्रचलत्, प्रचलन्, प्रचलति, प्रचलन्ति। प्रचलत् अत्र पश्यतु, द्वे अपि रूपे स्तः। यत्र यत्र विशेषतः भवति तस्मिन् पश्यतु, तत्र पश्यतु, प्रचलन्ति। अस्तु वा? भ्रमत्। कृष्णन् महोदय। भ्रमत्, भ्रमति, भ्रमति, भ्रमन्ति। पश्यामः। अन्तर्भवति। राधिका महोदय। अंतर्भवत्, अंतर्भवति, अंतर्भवन्ति। नमस्करोति। वीणा महोदय भवती वदतु। नमस्करोति will be नमस्कुर्वत्, नमस्कुर्वति, नमस्कुर्वन्ति। नमस्कुर्वत्, नमस्कुर्वति, नमस्कुर्वन्ति। अस्तु वा? अत्र शत्रुपदे सर्वासु विभक्तिषु अभ्यासः भवति। उदाहरणं लिख्। छात्राभ्यः दुग्धं ददातु। छात्रा इति तत्र लिङ्गं किं? छात्राभ्यः, छात्राभ्यः इति दत्तमस्ति न? स्त्रीलिङ्गे। अतः लिख् शत्रुप्रत्यये अपि स्त्रीलिङ्गे कस्यां विभक्त्यायां? ददातु इति चतुर्थी विभक्त्यायां भवति। वचनं किम्? बहुवचनं। द्विवचनं, बहुवचनम्। अस्तु वा? विभक्ति लिङ्ग, विभक्ति वचनं द्रष्टव्यम्। अतः लिख छात्राभ्यः दुग्धं ददातु, लिखन्तीभ्यः छात्राभ्यः दुग्धं ददातु। तत्र छात्राः इति पुल्लिङ्गे भवति चेत् किं भविष्यति? पुल्लिङ्गे छात्राय, छात्रा, छात्रा,
छात्रेभ्यः छात्रेभ्यः इति भवति छात्रेभ्यः चतुर्प्रत्ययं कथं भवति तत्र पठन् पठन्तौ पठन्तः पठन्तौ पठन्तौ पठन्तः पठते पठता पठद्भ्यां पठतः। पठद्भिः पठते पठद्भ्यां पठद्भ्यः अस्तु वा लिखद्भ्यः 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 छात्रेभ्यः दुग्धं दुग्धं ददातु ददातु इदानीम् अवगतं वा कथं निर्माणं करणीयम् इति भेदः अवगतं वा लिखन्तीभ्यः छात्राभ्यः लिखद्भ्यः छात्रेभ्यः छात्रेभ्यः इति दत्तमस्ति चेत् पुल्लिङ्गः बहुवचनं चतुर्थी विभक्ति एकमेकम् अभ्यासं पश्यामः इदानीं चित्रा महोदय भवती वदतु शाटिकां क्री धातोः उपयोगं करणीयं महिलानां समीपे धनं वर्तते समीपे धनं वर्तते महिलानां सप्तमी विभक्ति सप्तमी वा षष्ठी बहुवचनं अस्तु पश्यतु अतः तत्र बहुवचनं स्त्रीलिङ्गे महिलानां क्रीणति इति भवति न प्रथमा एकवचनं क्रीणति इति भवति यतः क्रीणाति इति लट्लकारे रूपम् अतः क्रीणति इति भवति क्रीणन्ति इति न क्रीणति इति नदीशब्दवत् षष्ठी बहुवचनं क्रीणतीनां नदीनां महिलानाम् अन्यत् सर्वं समानमेव दीस् टु क्रीणतीनां महिलानां अस्तु वा अवगतं वा क्रीणतीनाम् इति केन दत्तं स्त्रीलिङ्गः तत्र क्रीणाति इति एकवचने भवति इति कारणेन क्रीणति इति प्रथमा एकवचन शत्रुप्रत्ययं भवति अस्तु वा अतः नदीशब्दवत् क्रीणतीनां कृष्णन् महोदय भवान् धेनुभ्यः चतुर्थी विभक्ति स्त्रीलिङ्गम् अतः वचनमपि वदतु बहुवचनं धेनुभ्यः बहुवचनम् अस्तु वा चर् शत्रुप्रत्यये चरन्तीभ्यः चरन्ति इति भवति चरन्तीभ्यः धेनुभ्यः गोपालः जलं ददाति गं मालत्यै पुष्पं रोचते गं धातु मालत्यै चतुर्थी एकवचनं अतः गच्छन्त्यै मालत्यै पुष्पं रोचते गच्छन्त्यै मालत्यै पुष्पं रोचते विद्यार्थिनीनां प्रवासम् आयोजयिष्यति विद्यार्थिनीनां is षष्ठी विभक्ति स्त्रीलिङ्गे बहुवचनं अस्तु so crew will be कृतीनां no कुर्वन्तीनां कुर्वन्ति भवति वा प्रथमा एकवचने किं भवति लट्लकारे करोति इति रूपं भवति न करोति इति रूपं भवेत् चेत् शत्रुप्रत्यये किं भविष्यति न आगच्छति वा तत्र न आगच्छति ओके
So it will be kurvatinam. कुर्वतीनां विद्यार्थिनां विद्यार्थिनीनां प्रवासं प्रवासं आयोजयिष्यति. आयोजयिष्यति अस्तु वा तदेव कठिनं न यु जस्ट् हाव् टु अप्लै युर् मैण्ड् अस्तु वा चित्रा महोदय भवती वदतु भवती उप् प्लस् दिश् मातरं पश्यतु मातरं द्वितीया एकवचनं लिङ्ग भवती स्त्रीलिङ्ग अस्तु नद्यां नद्यां नदी नद्यों नद्यः नदीं नदीं सो उपदिशीम उपदिशन्तीम् उपदिश भवती उपदिशन्तीं द्वे अपि रूपे भवति भवती उक्तवती उपदिशन्ति उपदिशन्ति अपि भवति तादृश रूपाणि you just look at them carefully where you know both the rupas are both the forms are there pay more attention there astu va कृष्ण महोदय भवान् वदतु चोराः चोरः आरक्षाभ्यः स्त्रीलिङ्गे चतुर्थी विभक्ति बहुवचनम् अतः चोराः अनुधावन्तीभ्यः आरक्षाभ्यः बिभ्यति चोराः अनुधावन्तीभ्यः आरक्षाभ्यः बिभ्यति लेडी कांस्टेबल्स आर रनिंग बिहाइंड हिम राधिका भवती वदतु देवं भक्ताभ्यः प्रसादं करोति चतुर्थी बहुवचनं लिङ्गं स्त्रीलिङ्ग पूजकः देवं नमन्तीभ्यः प्र उपसर्गम् अस्ति तत्र उपसर्गं योजयित्वा वदतु प्रणमति प्रणमति इति लट्लकारस्य प्रथमा एकवचनं भवति न अतः प्रणम यू यूस् दट् अण्ड् से पूजकः देवं पूजकः देवं प्रणमन्तीभ्यः भक्ताभ्यः पुल्लिङ्गं भवति चेत् भक्तेभ्यः इति भवति न तदनुसारं शत्रुप्रत्ययमपि भिन्नं भवति तदेव द्रष्टव्यं तत्र कठिनं किमपि न चित्रं रच् युवत्या गीतं गायते इदानीं किं वीणा भगिनी वदतु वीणा महोदय वदतु रच् युवत्या गीतं गीयते so युवत्या is तृतीया विभक्ति एकवचनं लिङ्गं स्त्रीलिङ्ग अस्तु अतः so rach will become rachati so rachantia racha see I have racha dhatu different anyway you see you tell racha चित्रं रचन्त्या युवत्या गीतं गीयते रचयन्त्या रचयति रचयति भवति भिन्न भिन्न गणेषु भिन्न भिन्न रूपं भवति चित्रं च रच् इति तस्य लट्लकारः रचयति इति भवति रचयति इति अतः रचयन् इति पुल्लिङ्गे भवति शत्रुप्रत्ययं रचयन्ती इति स्त्रीलिङ्गे भवति चित्रं रचयन्त्या युवत्या गीतं गीयते अत्र पश्यतु नटाः अभिनयन्ति जनान् तोषयन्ति अत्र
नट अभिनयन्तः नटाः जनान् तोषयन्ति अभिनयकार्यमपि नटाः कुर्वन्ति तोषणकार्यमपि ते एव कुर्वन्ति अत्र कर्ता एकः एव नटाः एव ते अभिनयन्त नटाः अभिनयन्ति ते जनान् तोषयन्ति अतः प्रथमा एकवचने प्रथमा विभक्त्याम् अस्ति अत्र बहुवचनं नटाः इति बहुवचनम् अस्तु वा Mahodaye, the same question they same I'm question they sent the homework also. I'm not able to, Nataha, can you hear? I'm not able The to same break. question, like this type of question. Oh, are you able to now? Now I'm able to hear. Vadatu. Yeah, the same question. गृहकार्य में they sent. Yeah, Grihakaryam was like this. अभिनयति दर्शकाः प्रशंसन्ति. तत्र कर्ता दर्शकाः नटाः ये प्रथमा विभक्ति है ना? This is प्रथमा न तत्र किं दत्तमस्ति वाक्यं पठतु नटः अभिनयति दर्शकाः प्रशंसन्ति. अस्तु तत्र अभिनयकार्यं कः करोति नटः प्रशंसनकार्यं कः करोति के कुर्वन्ति दर्शकाः प्रशंसन्ति. तत्र दर्शकाः कं प्रशंसयन्ति अभिनयन्तं नटं तत्र अभिनयन्तम् इति भवेत् यतः प्रशंसनकार्यं इस् डन् बै द दर्शकाः कुर्वन्ति प्रशंसनकार्यं अभिनयकार्यं नटः करोति अत्र नटः अभिनयति स्वस्य नटनेन सः दर्शकान् तोषयति अत्र कर्ता एकः एव तत्र कर्ता भिन्नः कर्तारौ द्वे भवति न तत्र नटनकार्यम् एकः करोति तम् अन्ये प्रशंसयन्ति अस्तु वा अत्र नटनकार्यं नटः एव अभिनयनकार्यं नटः एव करोति सः एव जनान् तोषयति जनान् इति तत्र तद् द्वितीय बहुवचने दत्तमस्ति पश्यतु अस्तु वा Okay, I will just translate it in English. The dancer dances. The dancer makes the spectators happy. अस्तु वा कर्ता एकः एव नटनकार्यम् अभिनयनकार्यमपि सः करोति तोषणकार्यमपि सः एव करोति अस्मिन् वाक्ये किं भवति नटनकार्यं नटः करोति प्रशंसनकार्यं दर्शकाः कुर्वन्ति अस्तु वा अतः दर्शकाः नटं प्रशंसयन्ति कीदृशं नटम् अभिनयन्तं नटम् अस्तु वा अतः तदेव भेदः अपि अवगतं वा You understood what the difference is? All of you got it? Yes. Okay. Yeah. यन्त्रं चलति कार्यं करोति अत्रापि पश्यतु कार्यं करोति this is द्वितीया विभक्ति अत्र किं यन्त्रं चलति कार्यं करोति कार्यं कः करोति कार्यं करोति कर्ता कः अत्र चलनकार्यं कः चलनकार्यमपि यन्त्रेण कृतं यन्त्रमेव चलति यन्त्रमेव कार्यं करोति अतः कर्ता एकः एव पूर्वतन वाक्यं पश्यतु तत्रापि न अभिनयनकार्यमपि नटः एव कृतः
तोषणकार्यमपि सः एव कृतः अतः प्रथमाविभक्त्याम् अस्ति तत्र अस्तु वा अतः अत्र अपि पश्यतु यन्त्रं चलति कार्यमपि यन्त्रमेव करोति द machine is working and machine is working I mean it's very difficult to translate it in English परन्तु अत्र कर्तारौ द्वे न तत्र कर्ता एकः एव अतः कस्यां विभक्त्यां भवितव्यम् यन्त्रं चलति कार्यं करोति प्रथमा विभक्त्यां the moving machine is doing the work यन्त्रं चलति machine is moving means it's working like कार्यं करोति यतः कर्ता एकः एव तत्र अतः प्रथमा विभक्त्यां भवितव्यम् अस्तु वा इतोपि अभ्यासं कुर्मः चेत् अवगमनं सुलभं भवेत् कृष्ण महोदय भवान् वदतु भवती वात्सल्यं दर्शयति फलम् अनुभवति अस्तु वा कर्ता एक एव भवती एव भवति कर्ता ओके ओके भवती एव कर्ता वात्सल्यं दर्शयन्ती भवती फलम् अनुभवति वेरी गुड भवती वात्सल्यं दर्शयन्ति फलम् अनुभवन्ति अस्तु वा you can say it in any way but you said it right you got Chitra idanim it became clear वात्सल्यं दर्शयन्ति भवती फलम् अनुभवति वात्सल्यमपि भवती दर्शयति वात्सल्यं दर्शयति इति तस्य फलमपि भवत्याः एव भवति न वात्सल्यं दर्शयन्ति भवती फलम् अनुभवति नेक्स्ट वन राधिका अर्जुनः नमति तेन संशयः पृष्टः तेन सब्जेक्ट तेन इति दत्तमस्ति अतः तत्र किं भवितव्यम् तत्रापि कर्ता एकः एव परन्तु वाक्यं भिन्नम् अस्ति तत्र यतः कर्मणि प्रयोगः एकः अस्ति अत्र पश्यतु ऐ थिङ्क् इदानीं वदतु अर्जुनः नमति तेन संशयः पृष्टः नमता अर्जुन तदपि तृतीयाविभक्त्यामेव भवितव्यम् अस्तु वा अत्र प्रश्नान् पृच्छामः तत्र किं पृष्टः संशयः पृष्टः केन पृष्टः तेन पृष्टः तेन केन नमता तेन कः नमति अर्जुनः नमति अतः नमता अर्जुनेन संशयः पृष्टः नमनकार्यमपि अर्जुनः करोति संशय पृच्छनकार्यमपि सः एव करोति परन्तु अर्जुनः नमति सः संशयं पृच्छति इति न दत्तम् द्वौ अपि कर्तरिप्रयोगे न स्तः तत्र एकः कर्तरि प्रयोगे अस्ति अर्जुनः नमति इति कर्तरिप्रयोगः परन्तु तेन संशयः पृष्टः इति कर्मणि प्रयोगः अतः अर्जुनः नमति सर्वं तृतीयाविभक्त्यां भवितव्यम् अस्तु वा now you understand the difference between the previous sentence and this sentence see in the previous sentence bhavati vatsalyam darshayati phalam anubhavati suppose I say bhavati vatsalyam darshayati phalam anubhuyate bhavata anubhuyate suppose I had given that like that bhavati vatsalyam darshati bhavatya phalam anubhuyate then you will have the same thing understood
वात्सल्यं दर्शयन्त्या भवत्या फलम् अनुभूयते यतः द मेन सेंटेंस इज इन कर्मणि प्रयोग क्लियर and we'll do more sentence namata arjunena samshayah पृष्टः अत्र पश्यतु So the second sentence is usually the main sentence. yeah so you can say like this also arjunah अर्जुनः संशयं पृच्छति तेन नमनं कृतम् इति दत्तमस्ति चेत् इट् इस् नाट् गिवन् लैक् दट् सो देर् तेन संशयः पृष्टः इति अत्र दत्तमस्ति अतः we'll look at more sentences then you will know यानं गच्छति धूमं वमति इदानीं वीणा भवती वदतु यानं गच्छति धूमं वमति so yanam is the kartrupadam गमनकार्यं कः करोति यानं धूमं वमनकार्यं कः करोति अपि यानमति अतः कस्मिन् कस्यां विभक्त्यायां भवितव्यं तत्र प्रथमा विभक्ति वदतु यानमिति नपुंसकलिङ्गम् एकवचनं गच्छन् यानं गच्छन् वा गच्छत् गच्छति अतः नपुंसकलिङ्गः प्रथमा विभक्ति एकवचनं गच्छत् यानं धूमं वमति What does dhumam mean? This thing smoke it spits out smoke vamati actually means vamanam is vomiting like spits out it emits you can say astu va atra pashyatu yanam gacchati tena doomam vamyate iti dattam asti chet yanam gacchati like the तृतीय वाक्ये दत्तमस्ति न तदेव अत्र अहं परिवर्तनं करोमि यानं गच्छति तेन धूमं वम्यते इति दत्तमस्ति चेत् गच्छता यानेन धूमं वम्यते अस्तु वा परन्तु अत्र द्वे अपि कर्तरी प्रयोगे एव दत्तमस्ति कर्तरी प्रयोगे एव अस्ति Are you clear or you want more explanation? Avagatam na? Sarvaihi avagatam na? When we do more, you will understand. Idanim Chitra. Pautri katham shrunoti. Taya chalachitram Smaryate. पौत्री कथां शृणोति तया चलच्चित्रं सः तौति समतं किं स्मर्यते प्रश्नान् पृच्छतु भवतु किं स्मर्यते चलच्चित्रं स्मर्यते केन कया तया सा का तया means का कया कस्या विभक्त्यां भवितव्यं तया तृतीया विभक्ति अतः पौत्री अपि तृतीया विभक्त्येन पौत्र्या कथं चलचित्रं स्मर्यते कीदृश्या पौत्र्या कथाम् अतः शत्रुप्रतिमपि तृतीया एकवचने भवितव्यं कीदृश्या पौत्र्या पश्यतु कथां शृण्वत्या पौत्र्या चलच्चित्रं स्मर्यते संशयः अस्ति चेत् एकमेकं प्रश्नं पृच्छन् गच्छतु
From the end, you take the main verb, main action. प्रश्नं पृच्छन् गच्छतु. Okay. अवगतं वा चित्रा? आम् आम्. कृष्णन् महोदय भवतु. मित्राणि विचारं कथयन्ति चित्रं प्रसारितवन्तः. तत्र मित्राणि कर्ता, मित्राणि विचारं कथयन्ति, मित्राणि चित्रं प्रसारितवन्तः. So कथयन्ति बहुवचनं, कथयन्ति मित्राणि, कथयन्ति मित्राणि, विचारं कथयन्ति मित्राणि, चित्रं प्रसारितवन्तः. अत्र भवान् वदतु विभक्ति का वचनं किं, लिङ्गं किम्? मित्राणि एकवचनं, मित्राणि प्रथमा विभक्ति बहुवचनम्. अस्तु, प्रथमा विभक्ति. लिङ्गं नपुंसकलिङ्गं. मित्रम् इति पदं नपुंसकलिङ्गे भवति. फ्रेंड, बट that padam is in napumsakalingam. Ataha कथयन्ति मित्राणि. If it is pullinga, किं तत्र किं भविष्यति? मित्रः. कथयन्तः. कथयन्तः. मित्राणि इति अस्ति चेत् तत्र बालकाः इति, बालकाः विचारं कथयन्ति इति भवति चेत् तत्र कथयन्तः बालकाः चित्रं प्रसारितवन्तः. अस्तु वा? अस्तु. परन्तु मित्राणि इति नपुंसकलिङ्गे भवति, अतः कथयन्ति इति तत्र वक्तव्यं. कथयन्ति मित्राणि चित्रं प्रसारितवन्तः. कथनकार्यमपि मित्राणि एव कुर्वन्ति. चित्रस्य प्रसारणकार्यमपि ते एव कुर्वन्ति. अस्तु वा? अतः प्रथमाविभक्त्यां भवितव्यम्. अत्र नपुंसकलिङ्गः, मित्राणि इति नपुंसकलिङ्गः. अतः विमानम् अवतरति, तस्य चक्रं भूमौ घट्टितम् अभवत्. राधिका भवती वदतु. तस्य चक्रं भूमौ घटितम् अभवत्. तस्य चक्रं भूमौ घटितम् अभवत्. विमानचक्रं अस्तु. सो विभक्ति का तत्र? षष्ठी एकवचनं. अवतरतः विमानस्य चक्रं भूमौ घट्टितम् अभवत्. अस्तु वा? संशयः अस्ति चेत् प्रश्नं पृच्छामः चेत् उत्तरं स्पष्टं भवति तत्र. अस्तु वा? अवतरतः विमानस्य चक्रं भूमौ घट्टितम् अभवत्. तस्य इति, अतः विमानस्य इति भवितव्यं. विमानस्य इति चेत् षष्ठी एकवचनम्, अवतरन् इति चतुर्प्रत्ययस्य षष्ठी एकवचनरूपं भवितव्यं तत्र. अस्तु वा? क्लियर्? वीणा महोदय भवती वदतु. पुत्री सहायं करोति, तस्यां मातुः विशेष प्रीतिः. So tasyam is saptami. स्त्रीलिंगे सप्तमी एकवचनम्. अतः it will be karoti will become kurvatyam. Kurvatyam. Putri also will change. Putri also will be in. Sahayam kurvatyam putriam matuhu vishesha pritihi. अस्तु वा? चित्रा
बालकः विद्यालयं प्रत्यागच्छति तस्य स्यूतः विहीनः अभवत् तस्य स्यूतः विहीनः अभवत् कस्य स्यूतः विहीनः अभवत् बालकः स्यूतः विहीनः अभवत् विद्यालयं प्रत्यागच्छति तस्य स्यूतः विहीनः अभवत् अतः प्रश्नं किं भवति कस्य स्यूतः कस्य स्यूतः उत्तरं किं भवति कस्य तस्य बालकः बालक स्यूतः बालकस्य बालकस्य स्यूतः विहीनः विभक्ति का तत्र षष्ठी विभक्ति षष्ठी विभक्ति अस्तु अस्तु बालकस्य इति वदति शत्रुप्रत्ययं किं भवति तत्र प्रत्यागच्छति प्रत्यागतः प्रत्यागतः गच्छन् गच्छन्तौ गच्छन्तः प्रत्यागच्छतः विद्यालयं प्रत्यागच्छतः बालकस्य स्यूतः विहीनः अभवत् above it should be I think it is विद्यालयं प्रत्यागच्छतः बालकस्य स्यूतः विहीनः अभवत् अस्तु वा actually vidyaalayat iti it's okay but as long as you got the satru pratyam right vibhakti right understood What does mean? ek nimisham What does mean? vihina means lost vidya vihina means one who does not have I think syutah I think is the school bag Yes, but so that is why I felt vidyalayat pratyagachatah balakasya syutah vihinah abhavat the child comes back from school he comes back without the bag so that's why I felt pratyagachatah iti tatra dattam asti kila atah I thought it probably should be vidyalayat parantu it's okay as long as the Shatru Pratyaya Rupam you got correct. Understood, no? Kutrapi samshayah bhavet chet prashnani pruchantu. Step by step. Then you will understand how to get the answer by asking questions. Astu va? These are all Mishra Abhyasah in all the vibhaktis, in all the linga, in all the vachanas. Okay. इदानीं कृष्णमहोदय भवान् श्लोकं पठतु तत्र लङ्कां समासाद्य पुरीं रावणपालितां ददर्श सीतां ध्यायन्तीं शोकवनिकां गतम् ध्यायन्तीम् अशोकवनिकां गतं ध्यायन्तीम् अशोकवनिकां गतम् अन्वयः तद् पठतु हनुमान् अन्वयः पठतु भवान् कृष्णमहोदय अन्वयः हनुमान् रावणपालितां पुरीं लङ्कां समासाद्य तत्र अशोकवनिकां गतां ध्यायन्तीं सीतां ददर्श अस्तु वा वाल्मीकिरामायणे बालकाण्डे तत्र actually this is that संक्षेपरामायणं मध्ये आगच्छति
not in the original Ramayana, it is in the Sankshepa Ramayana. Tatra Lankam Samasadhya Purim Ravana Palitam Dadarsha Sitam Dhyayantim Ashoka Vanikam Gatam. Dhyayantim Mata Tatra Satru Pratyam Asti. Satrapatiyam. Hanuman Sitam Dadarsha. Kam Dadarsha, Sitam Dadarsha. Sitam Kaha Dadarsha. Dadarsha? Hanuman Dadarsha. Hanuman Dadarsha. कीदृशीं सीतां ध्यायन्तीं ध्यायन्तीं सीताम् सीताम्. इतोपि पुनः कीदृशीं सीताम् अशोकवनिकां अशोकवनिकां गताम्. गताम्. तत्र ध्यायन्ति इति सीता इत्यस्य विशेषणः भवति. हनुमान् सीतां ददर्श, हनुमान् ध्यायन्तीं सीतां ददर्श, हनुमान् अशोकवनिकां गतां ध्यायन्तीं सीतां ददर्श. ददर्श. इतः पूर्वं हनुमान् किं कृतवान्? हनुमान् लङ्कां समासाद्य. तत्र समासाद्य रूपं किम्? लबन्तम्. लेबन्तम् अपि समासाद्य. having reached समासाद्य रावणपालितां पुरीं लङ्कां. रावणेन पालितां पुरीं लङ्कापुरीं गतवान् हनुमान्. तत्र सीताम् अपश्यत्. अस्तु वा? अत्र ध्यायन्तीम् इति शत्रुप्रत्ययस्य उदाहरणम्. अत्र पश्यतु. राधिका भवती पठतु. गते तु रावणे सीतां प्रलपन्ती स मारुतिः उक्त्वा रामस्य वृत्तान्तं प्रददौ शाम्भुलीयताम्. गते तु रावणे सीतां प्रलपन्तीं स मारुतिः उक्त्वा रामस्य वृत्तान्तं प्रददौ चाङ्गुलीयकम्. अङ्गुलीयकप्रदानं रामोदन्तं. तत्र सुन्दरकाण्डे भवति. अत्र पश्यतु. अन्वयः पठतु राधिका. भवती अन्वयः अपि पठतु. रावणे तु गते सः मारुतिः प्रलपन्ती सीतां रामस्य वृत्तान्तं वा अङ्गुलीयकं च प्रददौ. अत्र शत्रुप्रत्ययं किं भवति? प्रलपन्ती इति. प्रलपति इति रूपं भवति न लट्लकारस्य. अतः न अस्ति अत्र. प्रलपन्ती सीताम् इति अस्ति. अतः प्रलपन्तीं सीताम्. अत्र एकोपि विशेषः प्रयोगः अस्ति संस्कृते. एक्चुअली दे कॉल इट इन इंग्लिश लोकेटिव अब्सोल्यूट. ओके. तस्य अर्थमपि समानमेव. शत्रुप्रत्ययस्य समान समथिंग सिमिलर. गते तु रावणे इति तत्र दत्तमस्ति किल. गते इति गतः. गतः प्रत्ययः किं कः तत्र गतः इति? इत्थप्रत्ययः. गते तु रावणे. अस्तु वा? रावणे. रावणे इति कस्यां विभक्त्याम् अस्ति? कस्यां विभक्त्यां? विभक्ति का तत्र? सप्तमी एकवचने. अस्तु वा? रावणे गते. So when you want to say something like, you know, समानकाले तस्मिन् काले समानकाले द्वे कर्म भवतः. रावणः गतः, हनुमान् सीतां किमपि उक्तवान्. So when you translate it in English, on Ravana's going away, Hanuman told about Rama to Sita. That is the gist. So that gate to Ravane iti na saptamyam bhavati na. This is called Sati Saptami in Sanskrit. In many places you get this usage is there. When two instances happen, two incidents happen. Ekah asti Ravanasya gamanam. Dvitiyah asti Hanuman Sita किमपि वदति. अस्तु वा? रावणस्य गमनानन्तरे समकाले एव भवतः द्वे कार्यं तत्र.
So something similar to this Shatru Pratyantam. This is called locative absolute. Locative is Saptami Vibhakti. Locative, no? Atah, this is called Sati Saptami. शिक्षावर्गे तदपि अस्ति सती सप्तमी इति विषय अपि पठामः अतः ऐ एम् जस्ट् गिविङ्ग् यु परिचयं ददामि अत्र गते तु रावणे श्लोकः अस्ति किल भजगोविन्दं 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 गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले इति तत्र अस्ति तत्रापि same meaning. Oh, foolish mind, think of Govinda. Samprapte sannihite kale. When your end is nearing, nahi nahi rakshati du cringe karane. The grammar is not going to help you. He's a man, you all know, I don't know whether you all know the story. Shakra was going, and one man was sitting and he was reading Samskrita Vyakaranam. Tasmin Samaya Shankaracharyah Uktavantah. Govindam Bhaja Samprapte Sannihite Kale. When your end comes, this Dukrinch Karane is a grammar, this thing, Karana Dhatu Patam. This is not going to help you. So, samprapte sannihite kale. Tatrapi saptamyam vibhaktyam samprapte. Sampraptaha iti taprateyam. Tasya saptami vibhaktyam ekavachane samprapte sannihite kale. When the end is nearing and it is approaching, at that time this grammar is not going to help you. So, tadrisha that type of usage, that is called Sati Saptami. Since it is there in the shloka, I thought I will just give an intro to it because in our syllabus it is there. Astu va? Anantaram patamaha Sati Saptami iti vishayam prati patamaha parantu atra uktavati. Katada. This is over. I think there is. So, I'll do one thing. I will take that Shanach just to give you just a small introduction. And Anantaram. Drishyate va? अस्तु इदानीं शानच् प्रत्ययः इति भवति तदेपि शत्रुप्रत्ययः एव परन्तु परस्मैपदधातुभ्यां शानच् प्रत्ययः इति भवति अस्तु वा शत्रुप्रत्ययः इति आत्मनेपदधातुभ्यां सारी परस्मैपदधातुभ्यां शत्रुप्रत्ययः भवति आत्मनेपदधातुभ्यां शानच् प्रत्ययः इति भवति in the same usage. अत्र पश्यन्तु एतत् सर्वं वयं दृष्टवन्तः न वर्तमानकालार्थे परस्मैपदी धातुभ्यः विशेषणत्वेन अपि उपयुज्यते सर्वासु विभक्तिषु सर्वं कृतवन्तः You are all familiar with all this, no? Yes. This is all Shatru Pratyanta. Astu. So this also we will come to. Atra तदापि शानच् प्रत्ययः इदानीं मीना महोदय भवती पठतु शानच् प्रत्ययः शानच् प्रत्ययः वर्तमानकालार्थे शत्रुशानच् इत्यनयोः अर्थः समानः इति अनयोः अर्थः समानः अनयोः मीन् दीस् टु शत्रु शानच् अनयोः द्वे अस्ति न शत्रु अस्ति शानच् अस्ति अनयोः अर्थः समानः एव आत्मनेपदिभ्यः उभयपदिभ्यः धातुभ्यः उभयपदिभ्यः इति केचन धातवः आत्मनेपदी अपि भवन्ति धातवः परस्मैपदी अपि भवन्ति डिफरेंट यूसेजेस यत्र परस्मैपदरूपं भवति तत्र शत्रुप्रत्ययं भवति सेम धातु यत्र तस्य आत्मनेपदरूपं भवति तत्र शानच् प्रत्ययं भवति तदेव
पठतु विशेषणत्वेन उपयुज्यते शत्रुप्रत्यये एव सर्वासु विभक्तिषु त्रिषु वचनेषु च त्रिषु लिङ्गेषु अपि पुल्लिङ्गे वन्दमानः अकारान्तः प्रथमा विभक्तिः एकवचनं स्त्रीलिङ्गे वन्दमाना आकारान्तः प्रथमा विभक्तिः एकवचनं नपुंसकलिङ्गे वन्दमानम् अकारान्तः प्रथमा विभक्तिः एकवचनम् अत्र बहु सुलभम् अस्ति वन्दमानः वन्दमाना वन्दमानं तदेव क्लेशः एव न भवति अस्तु वा चित्रा महोदय भवती पठतु शान च प्रत्ययः इष् that it is correct इष् आन् इष् आन इष् अधिकम् आन अधिकं अत्र समानम् आन in bracket शकारान्त चकारान्त इति इत् संज्ञा अतः तस्य लोपः भवति शत्रुप्रत्यये किम् अभवत् इष् इत् ऋ ओके इष् अपि तस्य अपि लोपः अभवत् ऋ इति तस्य अपि लोपः अभवत् अतः अत् इति एव अवशिष्टम् अभवत् न शत्रुप्रत्यये अत्र आन इति अवशिष्टं भवति इष् इति तस्य अपि लोपः भवति इच् इति तस्य अपि लोपः भवति आन इति मध्ये अस्ति किल तदेव भवति आन इति योजनीयं भवति धातुभ्यः आन मान पठतु पश्यामः रूपद्वयम् आनः मानः आनः बहुवचने लट् प्रत्यय लट् प्रथम पुरुषे अन्ते मुगामः मुगागमः इति भवितव्यं टङ्कणदोषः मुगागमः मुक् इति तस्य आगमः वन्दते वन्देते वन्दन्ते वन्दन्ते इति प्रथमपुरुष लट्लकार बहुवचनं भवति अन्ते न अत्र अन्ते इति चेत् तस्य म इति आगच्छति वन्दमानः अस्तु वा अस्तु वन्दते वन्देते वन्दन्ते वन्दन्ते इति प्रथमपुरुष बहुवचनं भवति लट्लकारे वन्दन्ते तत्र वन्दमानः अन्ते इति निष्कास्य वन्दमानः इति भवति मुगागमः I have to correct that slide मुक् इति मकारः मुक् इति चेत् मकारः मकारस्य आगमः भवति तत्र मकार आगच्छति अत्र वन्द तदनन्तरं मकारः आगच्छति वन्दमानः अस्तु वा आन इति अस्ति न आन इति तस्य पूर्वं म आगच्छति वन्दमानः परन्तु बहुवचने लट् प्रथमा पुरुषे अते इति बहुवचनरूपं भवति चेत् म तत्र न आगच्छति भुञ्जते तत्र भुञ्जन्ते इति न भुञ्जते इति अस्ति किल भुञ्ज् अतः तत्र आनः एव भवति प्रत्ययस्य आनः एव भवति अस्तु वा यु अण्डर्स्टुण्ड् then if you go to the Ekavachanam, it is same like Satrupratyaya Strilingam. You will understand. Actually, Muk Agamaha, Mugagamah, that Sarvatra Takkana Dosha Asti. I have to correct it. I will correct it. We will go to the next slide, then you will understand. Krishnan Mahodaya, Bhavan api idani patatu.
एक मानः वा आनः Hmm. एकवचने Yeah, this is Lat- Dvitiya Paddhati. That is to find out. द्वितीय पद्धति So, Dvitiya Paddhati, another way Paddhati. to find out. Hmm. एकवचने Hmm. लट् प्रथमा ते तः पूर्वः यदि यदि ह्रस्व आकारः स्यात् ह्रस्व आकारः तर्हि स्यात् तर्हि मृगामः मुगागमः। मुगागमः शत्रुप्रत्यये स्त्रीलिङ्गे कथं भवति तदेव न ह्रस्वाकारः चेत् इन्ति इति भवति न नकारम् इन्ति नकार सेम् रूल् यु रिमेम्बर् द सेम् रूल् तत्र शानच् यु रिमेम्बर् द सेम् रूल् कम्पते वर्धते वन्दते कम्पमानः वर्धमानः वन्दमानः अतः ते इति तस्य पूर्वं किं भवति ह्रस्वाकारः ह्रस्वकारम् This is the second way of establishing the form. Astu va? Purvam dattam tad eka paddhatihi. This is another way. Okay, kampate, vardhate, vandate iti. Te iti tasya purve hrasvakarah asti. Atah kampamanah, vardhamanah, vandhamanah. This line you read. अन्य कोऽपि स्वरः स्यात् मुगागमः न शेते क्रीणीते भुङ्क्ते शयानः क्रीणानः भुञ्जानः. So for this form you have to look at the prathama purusha latlakara bahuvachanam like in shatru pratyantam. There also we did the same thing, no? Patati patatah patanti. That ti nishkasya pataniti rupam nirdharitam abhavat na. You remember this how we started shatru pratyam. The same manner you have to look at the plural bahuvachanam. Astu va? And to decide ma asti va ma na asti. This is one way of knowing. I mean, but rest is very easy. Yataha, like Rama Shabdam, Rama Shabdam, Panam Shabdam only. No other confusion at all. Astu va? I mean, atra kartari shamach. Actually, परस्मैपद रूपम् आत्मनेपद रूपम् इति अस्ति धातवः सन्ति परन्तु केचन धातवः परस्मैपद धातवः अपि तेषाम् आत्मनेपद रूपं भवति कदा भवति परस्मैपद धातवः अपि आत्मनेपद रूपं तेषां भवति कदा कर्मणि प्रयोगे बालकः पठति बालकेन पठ्यते अस्तु वा अतः यू हाव कर्तरि शानच् दोस् आत्मनेपद धातवः तेषां कर्तरि शानच् इति भवति इदानीं दृष्टवन्तः न वन्दते सर्वं तत्सर्वं विद्यते सर्वं कर्तरि शानच् अनन्तरं कर्मणि शानच् अपि भवति परन्तु इदानीम् एतत् पश्यामः कर्तरि शानच् इति मान उदाहरणानि अस्तु इदानीं राधिका अस्ति वा मान वर्धन्ते वर्धमानः वर्धमाना वर्धमानम् अति सुलभम् अस्ति स्वर्धमानः स्वर्धमानः स्वर्धमानम् क्लेशः एव न अस्तु वा एतदेव द्रष्टव्यं मानव अथवा आन इति स्पर्धते यतः ते इति तस्य पूर्वं किं भवति ह्रस्व अकारः अतः स्पर्धन्ते स्पर्धते स्पर्धन्ते स्पर्धमानः भाषते भाषन्ते भाषमानः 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 त्रायते त्रैलः त्रायन्ते त्रायमानः त्रायमाना त्रायमानः
Gaya means to protect. Actually, Gayatri mantram Gayantam Trayati iti Gayatri. Trayate iti Gayatri. To protect. Meena Mahodaya, Bhavati Patatu. लज्जति लज्जते लज्जन्ते Hmm. लज्जमानः लज्जमाना लज्जमानम् यतते यतन्ते इस् अ बहुवचन यतमानः यतमाना यतमानम् अत्र आना आना शेते शी धातु शेरते इस् द बहुवचनम् शयानः शयाना शयानाम्. So that's a little, that end you have to change. Slightly different. Ata she, shayanaha. Manaha na atra. Mana, shayanaha. Chitra, bhavati putatu. Chitra? Bhavati putatu. कुरुते उभयपति कुर्वते कुर्वाणः कुर्वाणा कुरुते इति आत्मनेपदरूपं लट्लकार तत्र ते इति तस्य पूर्वम् उकारः अस्ति ह्रस्व अकारः न अतः कुर्वाणः इति भवति अस्तु वा जानीते ज्ञादातु जानते जानानः जानानः जानानम् जानानम् अस्तु वा भुङ्क्ते उभयपति अपवादः भुञ्जते भुञ्जानः भुञ्जाना भुञ्जानम् भुञ्जानम् अस्तु वा सो भुञ्जान What's the meaning of bunjana? Bunjana is to consume. Bhunkte. Bhunkte bhojayate harihi. Yes, bhunkte is to eat, to consume. Krishnan Mahodaya? Asti va? Patatu. Brute. Brute. Bru. Ubhayapadi. Ubhayapadi. Atmanepadaru. Bruvanaha. Bruvana. Bruvanam. Astu va? I am दशनिमिषं 10-15 शब्दमञ्जरीतः किमपि पठामः वा we will have that practice Okay. एतद् अग्रिमकक्षायां पश्यामः this I have shared this Ajanta Pullinga you will read it अस्तु वा now I'll stop sharing Bhavatah from the phone you can read. Astu va? Okay. Radhika, Bhavati patatu. The first Rama Shabdam. Phone मध्ये अहं प्रेषितवती अद्य. You must anytime you read Shabdam, no, you must read Akaranta Pullinga Rama Shabdaha. Astu? Patatu. Ajanta Pullinga Prakaranam. Sorry, Akaranta Pullinga Rama Shabdaha. Rama, Rama, Ramam, Rama, Ramena, Ramadhanam, Ramaihi, Ramaya, Ramadhanam, Ramebhyaha, Ramat, Ramadhanam, Ramebhyaha, Ramasya, Ramayoho, Ramana, Rame, Ramayoho, Rameshu. He Rama, He Rama, He Rama. Evam, Deva, Mukunda, Shiva, Hara, Prabhutayah. Sarve Shabdaha Tadeva Bhavanti. So there is also a footnote about Kutra na iti bhavati iti. That is a separate subject. We'll read it later. Anyway, I'll read the footnote. In Tritiya Ekavachana and Shashti Bahavachana, the letter N
will be generally changed to na when it comes after ra, sha, ru, etc. Devena, Mukundena, etc. Panini Sutram Rashabhyam Nonaha Samanapadeti. That will be, it's a separate subject. Will be. So then now, Veena, Mahodaya Bhavati Patatu. Ikaranta. इकारान्तः पुल्लिङ्गः हरिशब्दः हरिः हरिहरयः हे हरे हे हरि हे हरयः हरिं हरि हरीन् हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हर्योः हरीणां हरौ हर्योः हरीषु एवं रवि कवि मुनि विधि श्रीपति प्रभृतयः अस्तु वा इकारान्तः पुल्लिङ्गः पतिशब्दः when there are भिन्नरूपाणि भवन्ति तत्र दत्तमस्ति अतः कृष्ण इदानीं चित्रा भवती पठतु इकारान्तः पुल्लिङ्गः पतिशब्दः चित्रा इकारान्तः पुल्लिङ्गः पतिशब्दः पठतु इकारान्तः पुल्लिङ्ग पतिशब्दः प्रथमविभक्ति पतिः पति पतयः हे पते हे पति हे पतयः पतिं पति पती पत्या पतिभ्या पतिभिः पत्ये पतिभ्या पतिभ्यः पत्युः पत्युः पतिभ्यां पतिभ्यः पत्युः पत्योः पतीनां पत्यो पत्योः पतिषु अत्र पश्यतु हरि शब्द पति शब्द रूपाणि भिन्नानि भवन्ति न तदेव पति and sakhi are irregular basis in ikaranta. The words pati however is declined like hari when it stands as a at the end of a compound. Pati shabda on its own if it is there it is declined like this. Idanim patitavati na tadeva. Parantu at the end of a compound. Shripati, Sitapati, Bhupati, Nrupati iti bhavet chet. Tatra hari iti shabdavat bhavati. Astu va? I mean, all of you have this Shabdamanjari books with you? Yeah, not You all have, no? So, because this is a very, very important book. So, इदानीं कृष्ण महोदय भवान् इकारान्तः पुल्लिङ्गे सखी शब्दः पठतु तदपि न भिन्नरूपं सखी शब्दः इकारान्त पुल्लिङ्ग सखी शब्दः सख्या सखायौ सखा सखा सखायौ सखा सखा सखायौ सखायः हे सखे हे सखायौ हे सखायः सखायं सखायौ सखीन् सख्या सखिभ्यां सखिभिः सख्ये सखिभ्यां सखिभ्यः सख्युः सखिभ्यां सखिभ्यः सख्युः सख्योः सखीनां सख्यौ सख्योः सखिषु इदानीं इकारान्त पुल्लिङ्गे we saw three different hari pati sakhi forms are very very different no only certain things are same so tatra you have to look at where they are different kutra kutra binnam asti kadam bhavati iti tatra pashyantu atah कण्ठस्थी कुर्वन्तः चेत् it's very good okay then Radhika उकारान्तः पुल्लिङ्गः गुरु शब्द गुरुः गुरवः हे गुरु हे गुरु हे गुरवः गुरुणा गुरुभ्यां गुरुभिः गुरवे गुरुभ्यां गुरुभ्यः गुरुभ्यां गुरुभ्यः गुरोः गुरुणा गुरौ गुरोः गुरुषु एवं शम्भु विष्णु भानु सूनु प्रभृतयः अस्तु वा वीणा महोदय भवती पठतु ऋकारान्तः पुल्लिङ्गः ऋकारान्त पुल्लिङ्ग दातृशब्दः दाता दातारौ दातारः हे दातः हे दातारौ हे दातारः दातारं दातारौ दातॄन् दात्रा दातृभ्यां दातृभिः
दात्रे दातृभ्यां दातृभ्यः धातुः दातृभ्यां दातृभ्यः धातुः दात्रोः दातॄणां दातरि दात्रोः दातृषु एवं कर्तृ धातृ वक्तृ प्रभृतयः नप्तृ शब्दः अपि एवमेव. So nouns derived from roots with the affix tru, such as datru, kartru, etc., are to be declined as datru. They form their feminine by adding sri pratyaya e, datri, chatri, kartri iti. Astu va? Now Chitra. Madam, one doubt here. Ah. Dvitiya vibhakti bahuvachanam datrun. But ru, if there is ru, it will be nakaram or nakaram? Nakaram only, because there is a rule between ra and this thing, what all comes. That has to be explained separately. Okay. So we will look at it later on. Huh? Right. Okay. Okay. That we'll look at it later. Huh? Then Chitra bhavati padatu. पिता पितरौ sorry अकारान्त पुल्लिङ्ग पितृ शब्दः पिता पितरौ पितरः हे पितः हे पितरौ हे पितरः पितरं पितरौ पितॄन् पित्रा पितृभ्यां पितृभ्यः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु एवं पितृ एव भ्रातृ जामातृ देवृ सव्येष्टृ नृशब्दाः नृशब्दस्य षष्ठीवचने नृणाम् इति रूपद्वये विशेषः नृणाम्. So this is data, that is also rukaranta pullinga. Pitru is also rukaranta pullinga. Rupani भिन्नानि भवन्ति तत्र. अतः पृथक् दत्तम् अस्ति. Actually ऐकारान्त पुल्लिङ्गः. Then Krishnan Mahodaya, we'll finish this Ajanta pullinga so that next class we can take something else. ऐकारन्त पुल्लिङ्ग रै शब्दः. राहा रायौ रायः हे राहा हे रायौ हे रायः रायं रायौ रायः राया राभ्यां राभिः राये राभ्यां राभ्यः रायः राभ्यां राभ्यः रायः रायोः रायां. It's in the next page, next photo. No. Available. रायः रायोः रायां रायोः रायां रायां रायी रायो रायी रायोः रात्सु. अस्तु वा? राधिका ओकारान्तः पुल्लिङ्ग गोशब्दः. गौः गावः हे गोः हे गावो हे गावः गां गावं गाः गवा गोभ्यां गोभिः गवे गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः गोः गवोः गवां गवी गवोः गोषु. वीणा महोदय औकारान्तः पुल्लिङ्गः. औकारान्त पुल्लिङ्ग ग्लौ शब्दः. ग्लौः ग्लौवो ग्लावौ ग्लावः हे ग्लौः हे ग्लावौ हे ग्लावः ग्लावं ग्लावौ ग्लावः ग्लावा ग्लौभ्यां ग्लौभिः ग्लावे ग्लौभ्यां ग्लौभ्यः ग्लावः ग्लौभ्यां ग्लौभ्यः ग्लावः ग्लावोः ग्लावां ग्लावि ग्लावोः ग्लौषु इति अजन्त पुल्लिङ्ग प्रकारणम्. मृणालिनी इति आगतवती क्या? मृणालिनी? आं भगिनि. इदानीम् आगतवती वा? अहम् आरम्भतः एव अस्मि. आरम्भतः एव अस्मि.
परन्तु कक्षायां मध्ये वीडियो आन् करोतु महोदय। प्रवासे अस्मि। आम्, प्रवासे अस्मि इदानीम्, अतः अस्ति वा? अस्तु वा? अस्यां कक्षायाम् आगच्छति वा भवती? मुद्रणानि पश्यन्ति अस्मि। हा? मुद्रणानि पश्यन्ति अस्मि अहम्। अस्तु, कक्षायां प्रथमवारम् आगतवती वा? कक्षायां प्रथमवारम् आगतवती, गृहकार्यमपि कृतवती अहम्। अस्तु वा? अस्तु अस्तु अस्तु। कक्षायां भवति चेत् वीडियो आन् करोतु। अहं दृष्टवती न इदानीं। अस्तु, नौ इदानीं समापयामः। प्रार्थनां वदामि। अस्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्री गुरुभ्यो नमः। हरिः ॐ।